इदानीं प्रस्तावना प्रमुखः पाठः। प्रस्तावना एव सर्वत्र प्रमुखरूपेण भवति, अतः अस्याः आधुनिकपरिवेशे संस्कृतम् इति सान्दर्भिकसङ्गोष्ठ्याः विषये प्रास्ताविकं किञ्चित् वक्तुम् इदानीम् आह्वयामि अहं डॉक्टर रघुवीर प्रसाद शर्मा महोदयं। स्वागत्य प्रास्ताविकं स्थापय। सरस्वती मातुः चरणियो प्रणमामि। संस्कृत भारती विगत 40 वर्षेभ्यः अधिकानि एव अतीतानि संस्कृताय कार्यं करोति। तद्दृष्ट्या संस्कृत आचरणे अयं कार्यक्रमः वर्तते। अत्र अस्मिन् कार्यक्रमे मंचे विराजमानः केंद्रीय संस्कृत विश्वविद्यालयस्य निदेशक जयपुर परिसरस्य निदेशक महोदया, मम गुरुदेवाः आदरणीय प्रोफेसर सुदेश महोदयाः, तत्रैव अस्माकं सर्वेषां प्रेरणास्रोताः आदरणीयाः वै.एस्. रमेश महोदयाः, संस्कृतभारत्याः अध्यक्षाः श्रीमन्तः हरिशंकर भारद्वाज महोदयाः, अस्य आश्रमस्य संरक्षकः, विश्वगुरुदीप शोध संस्थानस्य अग्रे सारकाः महामंडलेश्वर ज्ञानेश्वरपुरी महोदयाः, समक्षे विराजमानाः सन्ति स्वामी अवतारपुरी महोदयाः। एते महामंडलेश्वर महेश्वरानंद महोदयानाम् अग्रिमाः भविष्यन्ति इति तथा वर्तते। पुनश्च अत्रैव अस्माकं मध्ये संस्कृत भारतीय प्रांत कार्यगणः वर्तते, तस्य सदस्याः अपि उपविष्टाः सन्ति। समक्षे विराजमानाः सन्ति श्री कृष्णकांत महोदयाः, अस्माकं जयपुर प्रान्तस्य प्रान्तमन्त्री, श्रीमन्तः चंद्रशेखर महोदयाः, अस्माकं जयपुर प्रान्तस्य सह प्रान्तमन्त्री, संतोष महोदयाः, अस्माकं कार्यालय प्रमुखः, गीता शिक्षण केंद्रं पश्यन्ति अस्माकं कमल किशोर चोटिया महोदयाः, आदरणीय प्रोफेसर विनोद महोदयाः, अस्माकं विद्वत् परिषदः कार्यं पश्यति। तत्रैव अस्माकं योगेन्द्रजी महोदयाः, संस्कृत भारती मध्ये कोश प्रमुखाः, प्रान्तकार्यगण सदस्याः, हजारीलाल भैरवा महोदयाः पृष्ठे उपविष्टाः सन्ति, अस्माकं प्रान्तकार्यकारिणी सदस्याः, कानारामजी जाट महोदयाः, अस्माकं जयपुर विभागस्य संयोजकाः। संस्कृत भारती निमित्तम् एते सर्वे अहोरात्रं सन्नद्धाः भवन्ति। सर्वदा अस्माकं कार्यं कथम् अग्रे भवेत् तदर्थम् एते प्रयत्नरताः भवन्ति। अत्र अद्य दिनं बहु उत्तमं वर्तते। राज्य सर्वकार द्वारा संस्कृत दिवसस्य पूर्वसन्ध्यायां विद्वत् सम्मान कार्यक्रमः समायोजितः। तत्र अस्माकं राष्ट्रीय संस्कृत संस्थानस्य पूर्वनिदेशिका प्रोफेसर भगवती सुदेश महोदयायाः अपि सम्माननं जातं। पुनश्च अस्य शोध संस्थानस्य ये कार्यं सम्यक् रूपेण पश्यन्ति श्रीमन्तः सुरेन्द्र महोदयाः, तेषामपि सम्माननं तत्र जातम्। अहं किञ्चित् मध्ये मंचं निवेदयामि यत् दुकुल प्रदानेन अस्माकं पक्षतः अपि तेषां स्वागतं करोतु। अत्र पाण्डुलिपि विषये पुनः संस्थानस्य कार्यं पथि आनेतुम् एतेषां प्रयत्नः श्लाघनीयः वर्तते। मधुसूदन ओझा साहित्योपरि महत् कार्यं कृतम्। इदानीं राजस्थाने MRC सेंटर यद् वर्तते अकाडेमी द्वारा संचालितं वीरेश्वर भवने, तत्र निर्देशक रूपेण कार्यं करोति। बहुनां पुस्तकानां लेखकः वर्तते। पुनः कार्यक्रमाणां संयोजनं कथं भवति तत्र महोदयस्य महान् अधिकारः वर्तते। इदानीम् अकाडेमी मध्ये महोदय स्वकीय विचारान् प्रस्तौति, अतः तस्य परिणति रूपेण वयं कार्यक्रमे दृष्टवन्तः। अकाडेमी अध्यक्ष महोदया या सा उक्तवती एकं बहु उत्तमः विषय महोदय द्वारा एव प्रेरितः स्यात् इति अहं चिन्तये।
यत् षष्ठीकक्षातः यथा लिपयः सन्ति, नेवारी वर्तते, ब्राह्मी वर्तते, शनैः शनैः बालकानां कृते ज्ञानं भवेत् चेत् द्वादशी पर्यन्तं यदा ते आगच्छन्तु तदा पर्यन्तं ते ये पाण्डुलिपयः सन्ति तान् पठितुं समर्थाः भवेयुः इति पाठ्यक्रमे अवश्यमेव भवेत्। अस्मिन् सर्वकारे भवति चेत् वरम्, आगामी सर्वकारे निश्चितरूपेण वयं संस्कृतभारतीजनाः प्रयत्नं कुर्मः तत् पाठ्यक्रमे एषः विषये आगच्छेत्। तो संस्कृत भारती द्वारा संस्कृतस्य प्रचाराय यत् कार्यं स्वीकृतं वर्षेभ्यः चलत् वर्तते तस्य प्रतिफलम् इदानीं दृश्यते। पूर्वं केवलं सम्भाषण शिबिरम् एव संस्कृत भारती अस्ति इति जनानां मनसि आसीत्, किन्तु शनैः शनैः यथा कालः गतः जनाः संस्कृत सम्भाषणं ज्ञातवन्तः, ते संस्कृत भारतीं विहाय अन्यत्र गतवन्तः, किन्तु हृदये संस्कृतम् आसीत्। तद्दृष्ट्या यस्मिन् क्षेत्रे ते गतवन्तः तस्मिन् क्षेत्रे एव कार्यम् आरब्धवन्तः। इदानीं तमिळ्नाडु मध्ये पुनः कर्णाटके संस्कृत भारत्या यत् कार्यं वर्तते तत् संस्कृत विद्यालयाः न सन्ति, तत्र सामान्य विद्यालयेषु अपि कार्यं न वर्तते, तत्र इंजीनियरिंग कॉलेज मध्ये कार्यं वर्तते, मेडिकल कॉलेज मध्ये कार्यं वर्तते। तस्य परिणतिरूपेण IIT यत्र वर्तते तत्र संस्कृतविषये इदानीं गम्भीरतया चिन्तनं जायमानम् अस्ति। नूतन शिक्षानीति मध्ये अपि तथैव वयं पश्यामः यत् यत्र कुत्रापि यस्य कस्यापि विषयस्य पाठः स्यात् अथवा धारा स्यात् तत्र संस्कृतस्य किं योगदानम् एतस्मिन् विषये इदानीं शोधकार्यं चलति। इंडियन नॉलेज सिस्टम यदि स्थापितं वर्तते तस्य उद्देश्यमपि एतदेव वर्तते। तो संस्कृत भारत्या कार्यं यद् लघु कार्यम् आसीत् सम्भाषण शिबिरम् इदानीं वृक्षरूपेण वटवृक्षरूपेण प्रसरितः वर्तते। तस्य परिणामः अयम् अस्ति यत् इदानीं सम्पूर्ण भारते एव न विदेशेषु अपि संस्कृतस्य महत् कार्यं प्रचलति। अमेरिका मध्ये संस्कृत कार्यालय द्वयस्य उद्घाटनं जातं। तत्र संवादशाला यथा अत्र काशी मध्ये चलति, दिल्ली मध्ये चलति, तथैव निरन्तर तत्र संवादशालायाः आरम्भः अभवत्। गल्फ कंट्रीज मध्ये अपि संस्कृतस्य इतः ये गताः व्यापार निमित्तं गता अस्माकं कार्यकर्तारः तत्र ते कार्यम् आरब्धवन्तः। रशिया मध्ये संस्कृत एकेडेमी वर्तते, तत्र संस्कृत एकेडेमी मध्ये अपि संस्कृतस्य कार्यं प्रचलति। ते जना वयं यद् दृष्ट्या चिन्तनं कुर्मः तथा भिन्नं चिन्तनं कुर्वन्ति। अस्माकं प्रतिदिनस्य पाठः भवति, वयं श्लोकं पठामः, गीतां पठामः, धार्मिकरीत्या वयं पठामः, अस्माकं चिन्तनमपि पुण्यार्जनं भवति। तेषां चिन्तनं पुण्यार्जनं नास्ति, तेषां चिन्तनम् अस्ति ऋषि एतद् लिखितवान् तर्हि किमर्थं लिखितवान्, एतस्य शब्दस्य प्रयोगं किमर्थं कृतवान्, एतस्य श्लोकस्य महत्त्वं किम् अस्ति, किमर्थं स युगपद् सहस्र सूर्याणां प्रकाशः भवति तादृशः तस्य प्रकाशः अस्ति इति किमर्थं स गीतायाम् उक्तवान्। तद्दृष्ट्या ते चिन्तनं कुर्वन्ति। तस्य चिन्तनस्य परिणामः एव अयं वर्तते यद् इदानीं विभिन्न क्षेत्रेषु शोधकार्यं प्रति गतिः वर्तते। अहमत्र सञ्चय पुस्तकालयं गतवान्, जयपुरे आसम्, 94 वर्षतः अहं जयपुरे अस्मि, किन्तु अहं 6-7 वर्षद्वयत्रये पूर्वं तस्मिन् पुस्तकालये गतवान्। तद् दृष्ट्वा आश्चर्यम् अनुभूतवान्। तावत् ग्रन्थाः अल्मीरा मध्ये तत् पिहिताः सन्ति, तेषाम् उपरि शोधकार्यं न जातं। किमर्थं न जातं? छात्राणां दृष्टिः तादृशी नास्ति। किं कुर्वन्ति? BEd कृत्वा, राजस्थानस्य तु अयं स्वभावः अस्ति, शास्त्रीं कृत्वा साक्षात् शिक्षाशास्त्रीं कुर्वन्ति, शिक्षाशास्त्रीं कुर्वन्ति, तदा तेषाम् उद्योगः भवति, तदा कथा समाप्ता भवति। इदानीं किञ्चित् छात्राणां प्रवृत्तिः परिवर्तिता। इदानीं छात्राः शोधकार्यं प्रति गतिशीलाः सन्ति। पुनः केन्द्रीय संस्कृत विश्वविद्यालये यथा कार्यं करोति, इदानीम् अहं गतवान्, तत् कार्यमपि दृष्टवान्, महत् परिवर्तनं जातं। तद्दृष्ट्या यथा सौविध्यं प्रकल्पितं छात्राणां कृते, अहं नूतनं भवनं दृष्टवान्, उत्तमं भवनम् अस्ति, तत् प्रशासकीय भवनम् अस्ति। तादृशं यदि शैक्षणिक भवनमपि स्यात् तदा बहु आनन्दस्य विषये भवेत्। प्रोफेसर् जनाः तादृशे वातावरणे उपविशेयुः, कार्यालये जनाः तादृशे वातावरणे उपविशन्ति, अहं सुखम् अनुभूतवान्, बहु सुन्दरं वर्तते। तथा संस्कृते परिवर्तनं, नो चेत् संस्कृतं किं मन्दिरे भवति स्म। इदानीं महोदय द्वारा एषु दिवसेषु एव संस्थानपक्षतः प्रतिविद्यालयम् एकः कार्यक्रमः प्रचलति, प्रतियोगितानाम् आयोजनं कुर्वन्तु, पुरस्कारं वयं दद्मः। अस्माकं विद्यालये अपि तथा अभवत्। वयं चिन्तनं कृतवन्तः किं पुरस्कारः आगमिष्यति, एक तो कॉपी आएगी और एक पेन आएगा, बस इति चिन्तनं। बहुभ्यः दिनेभ्यः तदेव चलति,
किन्तु यदा पुरस्कारः आगतः संस्थान्तः प्रथमदीक्षायाः कंप्लीट सेट गोल्ड मेडल सिल्वर मेडल एतत् सर्वम् आगतं छात्राणां तद् दृष्ट्वा तथा अभवत् अहं किमर्थं ते छात्रा माम् उक्तवन्तः गुरुजी ये सा मिलेगा मुझे पता नहीं था नहीं मैं भी श्लोक याद करता उनको मालूम है एक पेन देंगे एक कॉपी देंगे किमर्थम् अहं प्रयत्नं करोमि इति यदा प्रोत्साहनं सम्यक् भवति किञ्चित् इदानीं ते तद् मेडल स्थापयन्ति बहु सर्वे आगत्य बालकाः दृष्टवन्तः अस्माकं कृते सामान्यं सर्वं किन्तु ते दृष्टवन्तः तेषां प्रसन्नता अभवत् आगामि वर्षे अहमपि करोमि इति परिवर्तनं जायमानं वर्तते संस्कृतभारती अपि परिवर्तनस्य कार्यं कृतवती संस्कृतं जीवति बालकाः संस्कृतं वदन्ति वयं संस्कृतं भाषितुं समर्थाः स्मः शिबिराणि चालितुं समर्थाः स्मः यत्र कुत्रापि पूर्वम् अस्माकं शिबिरेषु धनं न भवति स्म दाल रोटी इति कृत्वा अपि वयं शिबिरं चालितवन्तः इदानीं सुखेन शिबिरं चलति पायसं भवति मोदकं भवति ज्ञानमपि भवति शास्त्रीयशिबिरमपि भवेत् वातावरणस्य परिवर्तनम् आनेतव्यं चेत् एतादृशाः कार्यक्रमाः भवेयुः अत्र प्राचार्याः सन्ति बहवः प्राचार्याः अस्माकं विद्यालयस्य मम निवेदनम् इदानीं नो बैग डे सैटरडे इति वर्तते शनिवासरे बैग् न भवतु इति मम निवेदनम् अस्ति अस्माकं ये प्रोफेसर् जनाः सन्ति शनिवासरे तादृशान् वयम् आहूय बालकानां समक्षे कार्यक्रमं कारयामः प्रधानाचार्याः भवन्तः अतः कार्यक्रमं कारयितुं भवन्तः सुखेन समर्थाः सन्ति तो 400 विद्यार्थिनः यदा एतादृशान् जनान् द्रक्ष्यन्ति एतेषां विचारान् श्रोष्यन्ति एतेषां तपोबलस्य प्रभावः भवति यथा भवताम् आरा अस्ति तथैव अग्रे ये जनाः उपविशन्ति तेषाम् उपरि प्रभावः गच्छति एतादृशाः जनाः यदा समक्षे आगच्छन्ति एतेषां दर्शनं वयं कुर्मः विचारान् शृण्मः तदा अस्माकं मनसि उत्साहः भवति वयमपि प्रेरिताः भवामः इदानीं कुत्रापि एते गच्छन्ति ते सर्वे वदन्ति भारते यदि संस्कृतं गतिशीलं वर्तते तर्हि एतेषां जनानां कृपया एव गतिशीलं वर्तते तस्य गतिशीलता अग्रे अपि सरतु नूतना जनाः आगच्छन्तु एकः गच्छति द्वितीयः आगच्छति अयं क्रमः चलेत् किन्तु प्रसारः अपि भवेत् तद्दृष्ट्या संस्कृतभारती कार्यक्रमान् करोति अस्माकं कार्यगणस्य प्रयत्नः भवति यत् सर्वदा कार्यं भवेत् सन्देशः गच्छेत् तद्दृष्ट्या वयं समर्पणेन कार्यं कुर्मः इदानीं महोदयानाम् अत्र पुस्तकस्य विमोचनं भविष्यति 10 वर्ष एतत् पुस्तकम् इदानीम् अस्ति विमोचनं भविष्यति एक निमेष मध्ये वयं द्रक्ष्यामः किं पुस्तकम् इति रामचरितमानस अस्ति एतस्य क्रोशियन् भाषा मध्ये अनुवादम् एकः जनः करोति ये क्रोशियन् वर्तते स हिन्दीमपि सम्यक् न जानाति इदानीमपि वयं अहं तु वारं वारं महोदयं वदामि महोदय आप जिस टोन में बोलते हैं ना वो टोन हिंदी वालों की व्यंग्य टोन में आती है वो ये बोलते सहज है वो समझते उल्टे हैं ऐसा किंचित गतिशील तादृशजनाः प्रयत्नं कृत्वा एतत् कार्यं 10 वर्षाणां प्रयत्नम् इदानीम् एकस्यां पोटल्यां वर्तते 10 वर्षाणि अधिकानि एव जातानि स्युः तत्रापि टाइपिंग करेक्शन इत्यादि सर्वं सञ्जातं किन्तु एतद् ईश्वरद्वारा चितः एव जनः वर्तते ये तस्मात् देशात् भारतम् आगत्य महामण्डलेश्वर भूत्वा रामचरितमानसस्य अनुवादं करोति क्रोशियन् जनानां कृते अद्भुत कार्यमेव वर्तते महोदयानामपि संस्कृतं प्रति समर्पणं वर्तते सर्वदा संस्कृतभारती निमित्तं वयं वदामः महोदय स्थानम् अपेक्षितं किमर्थं पृच्छति आगच्छतु करोतु स्नेहसम्बन्धः वर्तते स्नेहसम्बन्धस्य स्थापना कदा भवति यदा वयमपि समर्पणं कुर्मः अन्ये अपि अस्माकं प्रति त्यागभावनां धारयति तदा एतस्य वृद्धिः भवति तो अस्माकं संस्कृतभारत्याः कार्यं यदस्ति संस्कृतसप्ताहान्तर्गतं यद् कार्यम् अस्ति तदस्ति वयं जागरूकतां प्रसारयामः अस्माकम् आधुनिक परिवेशे संस्कृतम् इदानीम् अहम् उदाहरणं वदामि तत् प्रत्यक्षम् अस्ति भवन्तः प्रयोगं कृत्वा जानन्तु सार्धद्विवर्षपूर्वस्य वार्ता वर्तते अस्माकं संस्कृतशिक्षाविभागे कार्यरतः शिक्षकः अस्ति हरपुल जाट सः शिक्षकः लिवर रोग द्वारा ग्रसितः सोराइसिस आसीत् एम्स मध्ये उक्तवन्तः आप अपने काम निपेट लीजिए 3-4 महीने आपके जीवन के हैं तस्य एकं मित्रं सांवरलाल जी स ममापि परिचितः बहु स्नेहेन मम स्नेह संबंध वर्तते स माम् उक्तवान् ऐसा ऐसा हो गया और वो मेरे बड़े हितैषी हैं और मेरे बड़े प्रिय हैं तो अहम् एकं चिकित्सकम् आयुर्वेद चिकित्सकं जानामि स्म स सेवानिवृत्तः वर्तते अहं तं पृष्टवान् ऐसा ऐसा हो गया बोले उसकी हिम्मत है खर्चा करने की वो एम्स मध्ये स इदानीम् ऑपरेशन कारयति मम श्यालस्य अपि ऑपरेशन जातं 40 लाख रुपया व्ययः भविष्यति अत्र किमर्थं न करिष्यति
तं वयम् आनीतवन्तः मात्र 6 मास मध्ये यस्य जीवनं चिकित्सकः उक्तवान् यद् इदानीम् ऑपरेशन एव अस्ति तदपि लीवर मिलति चेत् वरं न मिलति चेत् एतस्य जीवनं समाप्तं जनद्वयं ताम् उत्थाय आनीतवन्तः स 6 मासाभ्यन्तरे विना शल्यक्रिया स्वस्थ अभवत् तस्य लीवर स्थिति तथा अभवत् यथा बालकस्य लीवर स्थिति भवति लीवर कारणात् तस्य किडनी द्वयमपि समाप्तम् आसीत् इदानीं किडनी अपि वर्किंग स्थितौ आगतम् तादृशम् अस्माकं तादृश आयुर्वेदः वर्तते तस्य एव वैद्यस्य दवा कः स्वीकरोति अस्माकं न वक्तव्यम् एतत् सर्वं रिकार्डिङ्ग् भवति तद् अग्रे न परि अस्माकं यः मन्त्री वर्तते स औषधं स्वीकरोति वैशिष्ट्यं तदस्ति SMS मध्ये हार्ट स्पेशलिस्ट ततः औषधं स्वीकृत्य स्वयं पिबति स औषधं स्वीकृत्य जनान् ये निर्धनः वर्तते तस्य सामर्थ्यं नास्ति ऑपरेशन कारयितुं स्टंट योजितुं तस्मै स ददाति 10,000 रुपये 20,000 रुपये में ले जाओ ठीक हो जाओ तो आयुर्वेद मध्ये तथा अस्ति वयं वास्तुशास्त्रं पश्यामः आगच्छति वदति एतस्य गृहे एषः दोषः अस्ति भवन्तः पश्यन्तु निश्चयेन दोषः भविष्यति दोषः भवति सः दोषः दूरीक्रियते चेत् तस्मिन् गृहे शान्तिः भवति वास्तुशास्त्रस्य एषः अस्ति भिन्न भिन्न शास्त्राणाम् अच्छा तत्सर्वं दूरे स्थाप्यते तु अन्येषां प्रयोगाः मम स्वकीय अनुभवः मधुसूदन ओझा महोदयस्य कादम्बिनी इति पुस्तकं वर्तते महोदयस्य संरक्षणे एव पुनः मार्गदर्शने एव वयं प्रयत्नं कृतवन्तः एतस्य फलितं कीदृशं वर्तते इति 6 मासानाम् अहं केवलं तत्र डाटा कलेक्शन् कृतवान् तद्वारा गतवर्षे उत्तमा वृष्टिः भवतु इति निश्चितमासीत् तद्वारा तत् कलेक्शन् कियत् पर्यन्तं वयं फरवरी पर्यन्तम् एतत् निश्चितं कृतवन्तः वृष्टिः बहु उत्तमा भविष्यति परिणामः उत्तमा एव वृष्टिः जाता तादृशं विज्ञानं वर्तते तस्य प्रसारः भवतु प्रसारं के करिष्यन्ति ये संस्कृतं ज्ञास्यन्ति कुतः आनेष्यामः संस्कृतभारती शिबिरं चालयति विद्यालयेषु योग्याः गच्छेयुः आधुनिक परिवेशे पुनः संस्कृतस्य प्रसारः भवतु इति भावनया अयं कार्यक्रमः स्थापितः अस्माकं ज्येष्ठाः अत्र सन्ति तेषां मार्गदर्शनं वयं प्राप्स्यामः इति उक्त्वा विरमामि।